इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः निक्षितः शास्त्री ऐषमो सैन्य सेनापतीनां द्विवार्षिक सम्मेलनस्य प्रथमं संस्करणम् अद्य आरभते पञ्चदिवसात्मकं सम्मेलनमिदं एप्रिल मासस्य एकविंशति दिनांक पर्यन्तं प्रचलिष्यति सम्मेलनस्य प्रथमे दिवसे सैन्य सेनापतयः अन्ये च वरिष्ठाधिकारिणः आभासीय सम्मेलनं करिष्यन्ति तदनन्तरं सम्मेलने उपस्थिताः सर्वे अधिकारिणः दिल्लीं प्राप्य महत्वपूर्ण विषयेषु विस्तरेण चर्चां विधास्यन्ति अस्माकं वार्ताहरैः संसूचितं यत् सैन्यप्रमुखः नौसैन्यप्रमुखः वायुसैन्यप्रमुखश्च सम्मेलनं सम्बोधयिष्यन्ति देशे G20 कार्यसमूहस्य शततमं सम्मेलनम् अद्य उत्तरप्रदेशस्य वाराणसी नगरे आरप्स्यते कृषि मुख्यवैज्ञानिकानां त्रिदिवसीय सभा ताज मध्ये आरप्स्यते तथा च प्रथमदिने उद्घाटनसत्रस्य शोभां केन्द्रीय राज्यपरिवहन राजमार्गस्य तथा च नागरिक विमानन राज्यमन्त्री जनरल सेवानिवृत्तः वीके सिंहः करिष्यति त्रिदिवसीय समागमस्य आयोजनं कृषि संशोधन शिक्षा विभागेन कृषि कृषक कल्याण मन्त्रालयेन च क्रियते G20 सदस्य राज्येभ्यः प्रायः 80 विदेशीयाः प्रतिनिधयः अस्मिन् कार्यक्रमे भागम् पर्यावरण वन जलवायु परिवर्तन मन्त्री भूपेन्द्र यादवः समुदीरितवान् यत् जलवायु परिवर्तनस्य प्रदूषणस्य जैव विविधतायाः क्षतेश्च अवरोधानां निवारणाय सामूहिक प्रयासस्य आवश्यकता विद्यते श्रीयादवः जापान देशस्य सापोरो नगरे जलवायु ऊर्जा पर्यावरण विषये G7 मन्त्रिसभायाः आभासीय सत्रं सम्बोधयन् आसीत् सः अवदत् यत् संयुक्तराष्ट्रसंघस्य जलवायु परिवर्तन परिषदः षष्ठे प्रतिवेदने जलवायु परिवर्तनात् रक्षणेन सह अस्माकं विकासस्य अपि आवश्यकता वर्तते प्रतिवेदने बोधितं यत् वैश्विक तापमानस्य वृद्धिं नियन्त्रयितुं ग्रीन हाउस वायुषु कार्बन डाइऑक्साइड इत्यस्य अधिकतमं न्यूनीकरणस्य आवश्यकता वर्तते G20 आभासीय अर्थव्यवस्था कार्यसमूहस्य द्वितीयं त्रिदिवसीय सम्मेलनम् अद्य हैदराबाद नगरे आरप्स्यते राज्यसंचारमन्त्री देवूसिंह चौहानः राज्य सामाजिक न्याय मन्त्री ए नारायणस्वामी च उद्घाटनसत्रे उपस्थितौ भविष्यतः भारतस्य अध्यक्षतायाः अन्तर्गतं G20 द्वितीया स्वास्थ्य कार्यसमूहस्योपवेशनम् अद्य आरभ्य गोवानगरे आरप्स्यते एकोनविंशतिः G20 सदस्य राज्येभ्यः दश आमन्त्रित राज्येभ्यः द्वाविंशतिः अन्ताराष्ट्रिय संघटनेभ्यः प्रतिनिधयः त्रिदिवसीय समागमे सहभागितां विधास्यन्ति नवदिल्ल्यां केन्द्रीय अन्वेषण विभागः आबकारी नीति प्रकरणम् आलक्ष्य मुख्यमन्त्री अरविन्द केजरीवालेन सह परिपृच्छा विहिता श्रीकेजरीवालः ह्यः 11 वादने केन्द्रीय अन्वेषण विभागं सम्मुखीकृतवान् अस्मिन्नेव क्रमे पूर्वं असौ राजघाटस्थले महात्मा गान्धिनं प्रति कुसुमाञ्जलिं समर्पितवान् तत्र पंजाबस्य मुख्यमन्त्री भगवन्त मानः अपि उपस्थितः आसीत् केन्द्रीय अन्वेषण विभागेन अधुना निरसनं प्राप्तं गतवर्षस्य दिल्ली आबकारी नीतिं सज्जीकर्तुम् अपि च तस्य कार्यान्वयने कथित भ्रष्टाचार प्रकरणमालक्ष्य परिपृच्छायै श्रीकेजरीवालं विधेः प्रपत्रं प्रेषितम् आसीत् दिल्ली आबकारी नीतेः प्रकरणे विगते वर्षे दिल्ल्याः लेफ्टिनेंट गवर्नर विनय कुमार सक्सेनावर्येण अस्यां नीत्यां विसंगतिनां प्रतिपादनानन्तरं निरीक्षणं प्रारब्धमासीत् केन्द्रीय अन्वेषण विभागेन अस्मिन् प्रकरणे नियमानां कथित उल्लंघनाय 15 आरोपीणां विरुध्य प्राथमिकी पञ्जीकारिता आसीत् इण्डियन प्रीमियर लीग प्रतिस्पर्धायां गतरात्रौ राजस्थान रॉयल्स दलेन गुजरात टाइटन्स इति दलं त्रिस्तोभैः पराजितम् इतः प्राक् मुम्बई इण्डियन्स दलेन 5 कोलकाता नाइट राइडर्स दलं पराजितम् अद्य बेंगलुरु नगरस्य एम चिन्नास्वामी क्रीडांगणे सायं 7:30 चेन्नई सुपर किंग्स दलेन साकं रॉयल चैलेंजर्स बेंगलुरु दलं स्पर्धिष्यते इति वार्ताः